परदेश्याः सेजमानस्य गृहस्य शः कुर्माणाः क्षेमस्थेः धैर्यवीर्यविजय अभयवर्ध आयुर्लारोग्यैश्वर्येण अमृतमुष्टगाम्यार्थसिद्ध्यर्थं किञ्चिदमनोदृढार्थवाप्यार्थसिद्ध्यर्थं राशाङ्गत्वार्य आनुकूल्यप्राप्तवाप्यार्थसिद्ध्यर्थं भगवद्भागवतकैङ्कर्य अभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थं विदेशकाले उद्योगस्थिराभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थं रुक्मिणी सत्यभामा गोदास नवनीतकृष्णस्वामिनः पादालन्दयो कमलालन्दयोः अष्टाशदेः सहस्रनामार्चनं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनितये वासिष्ठाय नमो नमः। विष्णवे नमः, विश्वस्मै नमः, ओं विष्णवे नमः, ओं मषक्कराय नमः, ओं भूतभव्यप्रभुवे नमः, भूतकृते नमः, भूतकृते नमः, बाबाय नमः, भूतात्मने नमः, ओं भूतभावाय नमः, परमात्मने नमः, स्थानं परमध्याय नमः, अव्याय नमः, पुरुषाय नमः, शास्त्रे नमः, क्षेत्रज्ञाय नमः, अक्षराय नमः, योगाय नमः, योगदानत्राय नमः, प्रधानभूतेश्वराय नमः, नाशमेश्वराय नमः, श्रीमते नमः, ओं सौम्याय नमः, ओं केशवाय नमः, पुरुषोत्तमाय नमः, सर्वस्मै नमः, सर्वाय नमः, शिवाय नमः, स्थानवे नमः, भूतादये नमः, ओं निधयाध्याय नमः, ओं सम्भाय नमः, वामनाय नमः, उत्तराय नमः, प्रभवे नमः, प्रभवे नमः, ईश्वराय नमः, ओं स्वयं नमः, शम्भवे नमः, आदित्याय नमः, क्षुराक्षाय नमः, महाशुनाय नमः, दादात्रेय दात्रे नमः, दादुत्तमाय नमः, प्रमेयाय नमः, ओं ऋषिकेशाय नमः, त्वनाभाय नमः, ओं अमरप्रभवे नमः, विश्वकर्मणे नमः, मनवे नमः, द्रष्टाय नमः, सृष्टाय नमः, सविरात्पदाय नमः, क्राय नमः, शाश्वताय नमः, कृष्णाय नमः, ओं लोहिताक्षाय नमः, रत्नाय नमः, प्रभुदाय नमः, त्रिगुणात्मने नमः, ओं पवित्राय नमः, मङ्गलां परस्मै नमः, ईशानाय नमः, प्राणदाय नमः, प्राणाय नमः, ओं ज्येष्ठाय नमः, श्रेष्ठाय नमः, प्रजापतये नमः, ओं हिरण्यगर्भाय नमः, भूगर्भाय नमः, माधवाय नमः, मधुसूदनाय नमः, ओं ईश्वराय नमः, विक्रमणे नमः, तन्विने नमः, वेदान्तक्रमाय नमः, अनुत्तमाय नमः, ओं दुराध्यक्षाय नमः, कृतज्ञाय नमः, ओं कृते नमः, आत्मदे नमः, श्रेष्ठाय नमः, शरणाय नमः, ओं शर्मणे नमः, श्रेयसे प्रजाभाय नमः, नमः, संवत्सराय नमः, ओं व्याधाय नमः, मृत्याय नमः, सर्वसहाय नमः, जाय नमः, ओं सर्वेश्वराय नमः, ओं सिद्धाय नमः, सिद्धये नमः, सिद्धवादये नमः, ओं अच्युताय नमः, विषावाय नमः, मयात्मने नमः, सर्वगुणस्ते नमः, ओं वसुवसुनसे नमः, ओं सत्याय नमः, समात्मने संविदाय नमः, समाय नमः, मोघाय नमः, पुण्डरीकाक्षाय नमः, षड्मे नमः, रुद्राय नमः, भैरवसे नमः, भद्राय नमः, ओं विश्वयोनये नमः, सस्रवशे नमः, मृदाय नमः, शाश्वतस्थानते नमः, मरोहराय नमः, ओं महातपसे नमः, ओं सर्वगाय नमः, सर्वद्भानुसक्षेणाय नमः, जनार्दनाय नमः, ओं वेदाय नमः, वेदये नमः, अभ्यङ्गाय नमः, दङ्गाय नमः, वेदोदय कवे लोकाध्यक्षाय नमः, सुराध्यक्षाय नमः, धर्माध्यक्षाय नमः, दागताय नमः, चतुरात्मने नमः, चतुर्व्यूहाय नमः, चतुर्दंष्ट्राय नमः, चतुर्भुजाय नमः, प्राजिष्मे नमः, ओं भोजनाय नमः, भोक्त्रे नमः, सहिष्णवे नमः, जगताय जनकाय नमः, जय नमः, चैत्रे नमः, सर्वगुण पुनर्वसे नमः, उपेन्द्राय नमः, वामनाय नमः, राम सामुखाय नमः, सुशेय नमः, ओं ऊर्जिताय नमः, दीन्द्राय नमः, सर्गाय नमः, ओं सर्गाय नमः, तदात्मनियमाय नमः, ओं यमाय नमः, ओं वेद्याय नमः, ओं वैद्याय नमः, सदायोगिने नमः, वीरज्ञाय नमः, ओं मधवे नमः, दीन्द्रियाय नमः, महामायाय नमः, ओं महोत्सवाय नमः, महाबालाय नमः, महाबुद्धे नमः, महावीर्याय नमः, ओं महाशक्त्यै नमः, ओं महातुर्ये नमः, ओं अनिर्देशविषये नमः, श्रीमदे नमः, ओं मे आत्मने नमः, ओं महात्मदे नमः, महेश्वासाय नमः, पुत्रे नमः, श्रीनिवासाय नमः, सदानन्दे नमः, ओं अनिरुद्धाय नमः, ओं सुरान्दाय नमः, गोविन्दाय नमः, नन्दे नमः, श्रीब्रह्माय नमः, हंसाय नमः, ओं सुवर्णाय नमः, ज्योत्तमाय नमः, हिरण्यनाभाय नमः, ओं सतपसे नमः, पद्मनाभाय नमः, प्रजापते नमः, ओं अमृत्याय नमः, सर्वत्रसे नमः, सिंहाय नमः, सिद्धात्रे नमः, सन्धिपते नमः, स्थिराय नमः, जाय नमः, ओं दुर्मर्शनाय नमः, ओं शास्त्रे नमः, सात्मने नमः, सुराय नमः, गुरुवे नमः, ओं गुरुतमाय नमः, धाम्ने नमः, सत्याय नमः, सत्यपराक्रमाय नमः, विषाय नमः, नमः, शक्ने नमः, वाशस्पदे नमः, ओं उदारदे नमः, करण्ये नमः, क्राम्ये नमः, श्रीमदे नमः, ओं न्यायाय नमः, नेत्राय नमः, समिताय नमः, सहस्रमूर्ते नमः, स्वात्मने नमः, सहस्राक्षाय नमः, सहस्रपदे नमः, वर्तमात्मने नमः, ओं संवर्तनाय नमः, संवर्तनाय नमः, संवर्ताय नमः, वह्नये नमः, अनिलाय नमः, धरणीधराय नमः, सुप्रदाय नमः, प्रसन्नात्मने नमः, ओं विश्वत्वभुजे नमः, ओं भुजये नमः, सत्कर्त्रे नमः, सत्कृताय नमः, साधरे नमः, ओं जाह्नवे नमः, नारायणाय नमः, नराय नमः, ओं असङ्ख्येयाय नमः, प्रमेयाय नमः, विशिष्टाय नमः, ओं सुषे नमः, सिद्धार्थ्ये नमः, ओं सिद्धिसङ्कल्पाय नमः, सिद्धिदाय नमः, सिद्धिसाधनाय नमः, विषाहिणे नमः, विषवाय नमः, विष्णवे नमः, ओं वृषपर्वणे नमः, वृषोधराय नमः, वर्तनाय नमः, वर्तमानाय नमः, वित्ताय नमः, सुधिसागराय नमः, सुभुजाय नमः, रुद्राय नमः, आत्मने नमः, ओं महेन्द्राय नमः, ओं वसुदाय नमः, ओं वसवे नमः, ओं वासवे नमः, नैरूपाय नमः, भरद्रूपाय नमः, सृष्टाय नमः, प्रकाशाय नमः, ओजस्तेजोत्राय नमः, मुदाय प्रकाशात्मने नमः, प्रदाम्नाय नमः, रुद्राय नमः, स्पष्टाक्षराय नमः, मन्त्राय नमः, चन्द्रां भास्करदेव नमः, मुदां सुप्ताय नमः, शशबुद्धमिश्रेषाय नमः, सुताय नमः, जगत्सेदवे नमः, ओं सत्यधर्मपराक्रमाय भूतभव्यः वर्णाधाय नमः, भवनाय नमः, भावनाय नमः, अण्डाय नमः, कामज्ञ कामकदे नमः, कान्ताय नमः, कामाय नमः, कामप्रदाय नमः, पप्रवे नमः, कादिकृदे नमः, कारुणाय नमः, नैतमाय नमः, सनाय नमः, तृष्याय नमः, रक्तरूपाय नमः, सस्यानन्द इष्टाय नमः, श्रेष्ठाय नमः, शिखण्डिकाय नमः, नैषाय नमः, साय नमः, क्रूरज्ञाय नमः, क्रूरभद्राय नमः, स्वाय नमः, वीरभाय नमः, अच्युताय नमः, प्रद्युताय नमः, प्राणाय नमः, प्राणदाय नमः, भाषा भानुषाय नमः, भामिजाय नमः, अधिष्ठानाय नमः, प्रमुखाय नमः, प्रतिष्ठाय नमः, ओं स्कन्दाय नमः, स्कन्दधराय नमः, दुर्याय नमः, वरदाय नमः, वायुवाय नमः, वासुदेवाय नमः, बृहत्पाय नमः, आदिदेवाय नमः, तन्द्राय नमः, अशोकाय नमः, धारणाय नमः, धाराय नमः, शूराय नमः, शौरये नमः, ओं जनेश्वराय नमः, अनुकूलाय नमः, सदात्मने नमः, पद्मने नमः, पद्मेश्वराय नमः, पद्मनाभाय नमः, अरविन्दाक्षाय नमः, पद्मगग्ने सर्वप्रदाय नमः, आद्याय नमः, ओं हृदाय नमः, दात्मने नमः, महाक्षाय नमः, घटध्वजाय नमः, दुलाय नमः, ओं सर्वाय नमः, ओं भीमाय नमः, समेघ्याय नमः, सर्वलक्षणलक्षण्याय नमः, लक्ष्मीपते नमः, ओं समिज्ञाय नमः, अक्षराय नमः, भुविदाय नमः, अगाय नमः, यदवे नमः, दामोदराय नमः, सहाय नमः, महीधराय नमः, महामायाय नमः, वयोधराय नमः, अमिताक्षाय नमः, शोभनाय नमः, देवाय नमः, श्रीगत्वाय नमः, परमेश्वराय नमः, कर्णाय नमः, गार्णाय नमः, कर्त्राय नमः, विगत्राय नमः, गहनाय नमः, गुणाय नमः, अहं व्यवस्थाय नमः, व्यवस्थानाय नमः, संस्थानाय नमः, स्थानवाय नमः, ध्रुवदे परद्ये नमः, वृष्टाय नमः, दुष्टाय नमः, रुष्टाय नमः, सुवेक्षणाय नमः, रामाय नमः, वीरमाय नमः, वृषाय नमः, अर्घाय नमः, न्याय नमः, न्याय नमः, न्याय नमः, वीराय नमः, शक्तिप्रदां श्रेष्ठाय नमः, धर्माय नमः, धर्मोत्तमाय नमः, गुण्डाय नमः, पुरुषाय नमः, प्राणाय नमः, प्राणदाय नमः, प्राणवाय नमः, पृथवे नमः, हिरण्यगर्भाय नमः, शत्रुघ्नाय नमः, व्याप्ताय नमः, वायवे नमः, अयोध्याय नमः, ऋतवे नमः, सुदर्शनकालाय नमः, परमेष्णे नमः, परिग्रहाय नमः, मुख्राय नमः, संवत्सराय नमः, दक्षाय नमः, श्रमाय नमः, विश्वदक्षिणे नमः, स्ताराय नमः, स्थावरस्थाय नमः, प्रमाणाय नमः, बीज अव्याय नमः, मन्त्राय नमः, अनर्थाय नमः, महाघोषाय नमः, महाभोगाय नमः, महाधनाय नमः, निगुणाय नमः, दर्शाय नमः, भुवे नमः, धनुर्वाय नमः, महामाय नक्षत्रेणे नमः, नक्षत्रे नमः, शमाय नमः, शमाय नमः, समिध्यानाय नमः, विद्याय नमः, विद्याय नमः, महेज्ञाय नमः, कृतवे नमः, सत्राय नमः, सदानन्दे नमः, सर्वदर्शिने नमः, मुदात्मने नमः, सर्वज्ञाय नमः, ज्ञानोत्तमाय नमः, सुखदाय नमः, सुमुखाय नमः, सूक्ष्माय नमः, सुगोक्षणाय नमः, सुखदाय नमः, सुखदे नमः, मनोहराय नमः, जितक्रोधाय नमः, वीरबाहवे नमः, उदाराणाय नमः, स्वावाहनाय नमः, स्वसाय नमः, व्यापिने नमः, नैगात्मने नैककर्मकृते नमः, स्लाय नमः, स्लाय नमः, वत्सिने नमः, रत्नगर्भाय नमः, गणेश्वराय धर्मकृते नमः, धर्मकृते नमः, धर्मिणे नमः, सत्यास्तवे नमः, क्षराय नमः, क्षराय नमः, अभिज्ञात्रे नमः, सहस्रांशविधात्रे नमः, कृतलक्षणाय नमः, कविस्तिने नमः, स्वस्तिदाय नमः, सिंहाय नमः, भूतमहेश्वराय नमः, आदिदेवाय नमः, महादेवाय नमः, देवेशाय नमः, देवपुरुषाय नमः, रुद्राय नमः, गुप्ताय नमः, गुप्ताय नमः, ज्ञानोत्तमाय नमः, पुराणाय नमः, सर्वत्र भोक्ताय नमः, कवीन्द्राय नमः, पूरिदक्षिणाय नमः, सोमाय नमः, बुधाय नमः, सोमाय नमः, पुरुषाय नमः, पुरुषोत्तमाय नमः, जयाय नमः, सत्यसन्धाय नमः, दासरथाय नमः, सात्वताम्पदे नमः, जीवाय नमः, विनिताक्षाय नमः, गुन्दाय नमः, अमृतविक्रमाय नमः, अम्बोनिधिये नमः, महादिदेशाय नमः, अनन्तात्मने नमः, अन्तकाय नमः, मचाय नमः, महार्घाय नमः, स्वाप्याय नमः, जिदानन्दाय नमः, प्रमोदाय नमः, अनन्ताय नमः, नन्दाय नमः, नन्दिने नमः, नन्दाय नमः, सत्यधर्माय नमः, त्रिविक्रमार्षे नमः, अभिलाषार्याय नमः, कृतज्ञाय नमः, मेदिनीपदे नमः, त्रिपदाय नमः, त्रिसाध्यक्षाय नमः, महाशृङ्गाय नमः, कृताकृते नमः, महावराहाय नमः, गोविन्दाय नमः, सुषेणाय नमः, गणगाङ्गदेव गुह्याय नमः, कविराजकारणाय गुप्ताय नमः, चक्रधराय नमः, व्यासाय नमः, सौम्याय नमः, अजिताय नमः, कृष्णाय नमः, त्रिधाय नमः, संकृष्णाय नमः, अच्युताय नमः, वर्णाय नमः, आत्माय नमः, वंशाय नमः, सुराक्षाय नमः, महामनसे नमः, भगवते नमः, भगवते नमः, आनन्दमलमाय नमः, मलाय नमः, आदित्याय नमः, ज्योतिरात्माय नमः, वैष्णवे नमः, हरिसत्तमं नमः, सुधन्नवे नमः, गण्डपशवे नमः, कर्णाय नमः, सुरप्रदाय नमः, द्वस्पृशे नमः, सर्वत्र व्यासाय नमः, वचस्पते नमः, अयोनिजाय नमः, त्रिसाम्ने नमः, सामगाय नमः, साम्ने निर्वाणाय नमः, विष्णाय नमः, विषाय नमः, सन्न्यासिने नमः, समाय नमः, शान्ताय नमः, निष्ठाय नमः, शान्तिपराय नमः, स्वाम्याय नमः, सन्धिरे नमः, श्रेष्ठाय नमः, कुन्दाय कुलेश गोविदाय नमः, गोपतरे नमः, गोप्तरे नमः, वृषावाक्षाय वृषप्राणाय नमः, संशय शिवाय नमः, शिवसाय श्रीवासाय नमः, श्रीदेव नमः, चिदाम्बराय नमः, श्रीराय नमः, श्रीनिवासाय श्रीदेव नमः, श्रीभवनाय नमः, श्रीराय नमः, श्रीहराय नमः, श्रेयसे नमः, श्रीमते नमः, लोकाध्यक्षाय नमः, सुक्षाय नमः, शृङ्गाय नमः, सदाभ्य नन्दिने नमः, ज्योतिर्गणेश्वराय नमः, विजितात्मने नमः, उदयात्म सत्कीर्तन छिन्न संशयाय नमः, उदीरणाय नमः, सर्वशक्षिषे नमः, मुनीषाय नमः, शाश्वतश्रेयाय नमः, कृष्णाय नमः, कृष्णाय नमः, बुधे नमः, शोभनाय नमः, शोभनाक्षाय शिष्मते नमः, अक्षताय नमः, कुम्भाय नमः, என்னும் திருநாமம் தின்னம் நகரமே சர்வம் நவநீதமயம் நவநீத கிருஷ்ணன் கடாட்சம் என்றும்.